गणनान्त्वगणपतिगृं हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन स देवो याति भुवना विपश्यन् अग्निन्दो तम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाम् चतुष्पदमुत चद्विपदा निष्क्रीतो यञ यज्ञियम् भागमेतुरायस्पोषायजमानस्य सन्तु प्रत्यधिदेवता सहिताय आदित्याय नमः ॐ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव वाजस्य सङ्गते अप्सु मे सोमो भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरेमिमायसलीलानि तक्षती एकपदी द्विपदी स चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरपरमे व्योमन् ओ प्रत्यधिदेवता सहिताय सोमाय नमः ॐ अग्निर्मूर्धदिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरनिवेशनी यच्छ नः शर्म सप्रथा क्षेत्रस्य पतिना वयगुम्हिते नेव दयामसि पोषयित्वा पोषयित्मासनो मृडा कीदृशे ॐ अधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः ओ मुद्बुद्ध्यस्वाग्ने प्रतिजागृह्येणमिष्टा पूर्ते स गुंसु जेथामयम् च पुनः कण्वाग्रस्त्वापितरम् युवानमन्वातागुंस्येत्वयितम् मेतम् इदम् विष्णुर्विचक्रमेऽत्रेधानिदधे पदम् समूढमस्य मूढमस्य सुरे विष्णो रराटमसि ओः पृष्ठमसि विष्णोऽस्न्यत्रे विष्णो एस्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासुद्रविनन्ध्ये हि चित्रम् इन्द्रमरुत्व इह पाहि अपि तस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयः सु यज्ञाः ब्रह्म प्रथमम् सुरुचो वेन आवह स उपमा अस्य विष्ठा सतश्च योनिमसतश्च निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवः शुक्राय भरद्वं भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैर्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी बासुनारिषु सुपत्नी महमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ अधिदेवता, प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु महा प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयेण यमयमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओम् प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ mm. कयानश्चित्र आभुवदूती सदा वृधः सखा mm. कया सचिष्ठया वृता आयङ्गौः प्रश्निरक्रमे दसनन्मातरम् पुनः mm. पितरम् च यत्ते देवे निरृतिरबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ प्रत्यधिदेवता सहिताय राघवे नमः केतुम् केतवे के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् मयिषो मृगाणाम् श्येनो गृधिरा नागस्वधितिर्वना नागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् वयोधा चन्द्रम् मृगिम् पूर्वीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते यूवस्व ओ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः